द्वितीय स्कंदः अथ षड्विंशोऽध्यायः 26th chapter from श्लोका 1 श्री भगवानुवाच अथ ते सम्प्रवक्ष्यामि तत्त्वानां लक्षणं पृथक् यद्विदित्वा विमुच्येत पुरुषः प्राकृतैर्गुणैः ज्ञानं निःश्रेयसार्थाय पुरुषस्य आत्मदर्शनम् यदाहुर्वर्णयेतत्ते हृदयग्रन्थिभेदनम् अनादिरात्मा पुरुषः निर्गुण प्रकृतेः परः प्रत्यग्धामा स्वयं ज्योतिः विश्वं येन समन्वितम् एष प्रकृतिं सूक्ष्मान् दैवीं गुणमयीं विभुः विवृच्छयैवोपगताम् अभ्यपद्यत लीलया विचित्रा सृजति स्वरूपा प्रकृतिं प्रजाः विलोक्य मुमुहे सद्यः स इह ज्ञानगूहया संवरादिध्यानेन कर्तृत्वं प्रकृतेः पुमान् कर्मसु क्रियमाणेषु गुणैरात्मनि मन्यते संस्कृतिर्बन्धः
च तत्कृतम् भवति अकर्तुरीशस्य साक्षिणो निर्वृतात्मनः भवति अकर्तुरीशस्य कार्यकारणकर्तृत्वे कारणं प्रकृतिं विदुः भोक्तृत्वे सुखदुःखानां पुरुषं प्रकृतेः परम् देवहूतिरुवाच प्रकृतेः पुरुषस्यापि लक्षणं पुरुषोत्तम योगी कारणयोरस्य तदसच्चयदात्मकम् श्रीभगवानुवाच यत्तत्त्रिगुणमव्यक्तम् नित्यं सदसदात्मकम् प्रधानं प्रकृतिं प्राहुः विशेषं विशेषवत् पंचभिर्ब्रह्म चतुर्भिः दशभिस्तथा एतच्चतुर्विंशतिकम् गणं प्राधानिकं विदुः महाभूतानि पञ्चैव भूरापोऽग्निर्मरुन्नभः तन्मात्राणि च तावन्ति गन्धादीनि मतानि मे इन्द्रियाणि दशश्रोत्रम्
त्वद्दृग् रसननासिकाः वाक्करौ चरणौ मेढ्रम् वायुर्दशम उच्यते मनोबुद्धिरहङ्कारः चित्तनित्यन्तरात्मकम् चतुर्धा लक्ष्यते भेदः लक्षणरूपया एतावानेव सङ्ख्यातः ब्रह्मणः सगुणस्य सन्निवेशो मया प्रोक्तः यः कालः पञ्चविंशकः प्रभावं पौरुषं प्राहुः कालमेके यतो भयम् अहंकार विमूढस्य कर्तुः प्रकृतिमीयुषः प्रकृतेर्गुणसाम्यस्य शेषस्य मानवी चेष्टा यतः स भगवान् काल इत्युपलक्षितः अन्तः पुरुषरूपेण कालरूपेण यो बहिः समन्वेत्येष तत्त्वानाम् भगवान् आत्ममायया दैवाच्युभितधर्मिण्या तस्यां योनौ परः पुमान् आधत्त वीर्यं स सूत महत्तत्त्वं हिरण्मयम्
विश्वमात्मगतं व्यञ्जन् कूटस्थो जगदङ्कुरः स्वतेजसा पिबत्तीव्रम् आत्मप्रस्वापनं तमः यत्तत्सत्त्वगुणं स्वच्छम् शान्तं भगवतः पदम् यदाहुर्वासुदेवाख्यम् तं तन्महदात्मकम् स्वच्छत्वम् अविकारित्वम् शान्तत्वम् इति चेतसः वृत्तिभिर्लक्षणं प्रोक्तम् यथापां प्रकृतिः परा महत्तत्त्वादिकुर्वाणात् भगवद्वीर्यसम्भवात् क्रियाशक्तिः अहङ्कारः विविधः समपद्यत वैकारिकस्तैजसश्च तामसश्च यतो भवः मनश्च इन्द्रियाणां च मनसश्च इन्द्रियाणां च भूतानां महतामपि सहस्रशिरसं साक्षात् तमनन्तं प्रचक्षते संकर्षणाख्यं पुरुषम् भूतेन्द्रियमनोमयम् कर्तृत्वं करणत्वं च कार्यत्वं चेति लक्षणम् शान्त
घोर विमूढत्वम् इति वा स्यादहङ्कृतेः वैकारिकाद्विकुर्वाणात् मनस्तत्त्वम् अजायत यत्सङ्कल्पविकल्पाभ्याम् वर्तते कामसम्भवः यद्विदुर्हि अनिरुद्धाख्यम् ऋषिकाणामधीश्वरम् शारदेन्दीवरश्यामम् सम्राज्यं योगिभिश्शनैः तैजसा तु विकुर्वाणात् बुद्धितत्त्वम् अभूत्सति द्रव्यस्फुरणविज्ञानम् इन्द्रियाणामनुग्रहः अर्थाश्रयत्वं शब्दस्य संशयोत विपर्यासः क्षयस्मृतिरेव च पाप इत्युच्यते बुद्धेः लक्षणं वृत्तितः पृथक् तैजसानिन्द्रियाण्येव क्रियाज्ञानविभागशः प्राणस्य हि क्रियाशक्तिः बुद्धेर्विज्ञानशक्तिता तामसा च विकुर्वाणा भगवद्वीर्यचोदितात् शब्दमात्रम् अभूत् तस्मात् अवश्रोत्रं तु शब्दगम्
द्रष्टुर्लिङ्गत्वमेव च तन्मात्रत्वं च नभसः लक्षणं कवयो विदुः भूतानां छिद्रगातृत्वम् बहिरन्तरमेव च प्राणेन्द्रियात्मदिश्यत्वम् नभसो वृत्तिलक्षणम् नभसः शब्दतन्मात्रात् कालगत्या विकुर्वतः स्पर्शो भवत्ततो वायुः तत्स्पर्शस्य च संग्रहः श्री हरये नमः।